संस्कृतसंस्थानेन आयोजिते अस्मिन् कार्यक्रमे आत्मनः संस्कृताय समर्पणं कर्तुं सम्प्राप्ताः स्मः। वयं संस्कृतनिमित्तम् अस्माकं जीवनम् आरब्धवन्तः स्मः, अतः वयं धन्याः स्मः। यतः संस्कृतविषये उच्यते इयं भाषा देवभाषा, संस्कृतं देवभाषा अस्ति। तर्हि देवभाषा अस्ति, देवभाषायाः व्यवहाराय संस्कृतम् अस्माकं जीवनम् आनेतुं वयम् अत्र सम्प्राप्ताः स्मः इति कारणेन वयं के देवाः। नाम देवानाम् आलम्बनम् अस्माभिः अस्माकं जीवने आनीयते। वयं देवाः भवितुम् इच्छामः, तर्हि वयमपि देवाः एव। यतः एका पङ्क्तिः अस्ति, देवानां यजनं वयं कथं कुर्मः? देवो भूत्वा देवं यजेत्। तत्र वयं देवाः कथं भवितुम् अर्हामः? तर्हि उभयविधरूपेण अस्माभिः देवेन भाव्यम्, देवैः भाव्यम्। कथं? शारीरिकरूपेण, आन्तरिकरूपेण। शारीरिकरूपेण वयं देवाः भवामः, आन्तरिकरूपेण च देवाः भवामः। तदा वयं संस्कृतम् अधिगन्तुं शक्नुमः, पठितुं शक्नुमः, संस्कृतव्यवहारं कर्तुं शक्नुमः। यतः संस्कृतं देवानां, देवैः साकं सम्बन्धः अस्ति। संस्कृतनिमित्तं यः कश्चनापि आगच्छति सः देवः अस्ति। देवः अस्ति। किमर्थं देवः अस्ति? एतद् उपलक्षणम् अस्ति इति चिन्त्यताम्। देवः अस्ति इत्युक्ते एकम् उपलक्षणम् अस्ति अस्माकं, वयं देवः। किमपि लक्षणं कुर्मः खलु, उदाहरणरूपेण कस्यचित् लक्षणं कुर्मः। घटः इत्युक्ते यत्र जलं भवति, यत्र जलस्य शीतलत्वं भवति, स घटः। मृत्तिका कीदृशमपि स्यात्, कीदृशी अपि मृत्तिका स्यात्, किन्तु घटः इत्युक्ते कः? घटस्य परिभाषां कुर्मः तर्हि घटः यत्र जलं शीतलं भवति, यत्र जलम् आगत्य माधुर्यं प्राप्नोति, तद्वदेव अस्ति संस्कृतम्। तर्हि तत् संस्कृतम् अस्मासु आगच्छेत्। वयम् एतेषु दिनेषु दृष्टवन्तः संस्कृतं सरलं। या भावना अस्माकं मनस्सु आसीत्, वयं चिन्तयन्तः स्मः, अस्माकं समाजे एका प्रख्यातिः वर्तते, संस्कृतं कठिनं। तत्तु इदानीम् अस्माकं व्यपगतं स्यात्। अत्र अस्माकं पाचकः सत्रेषु भवति वा? न भवति, किन्तु सः अपि संस्कृतम् आरब्धवान्। पाचकः अपि वयं संस्कृतेन व्यवहरामः, संस्कृतेन वदति। उत्तरं यद्यपि संस्कृतेन न वदेत्, किन्तु अस्माकं कार्यं सः संस्कृतं श्रुत्वा करोति। अत्रत्यः भवनस्य मुख्यः यः पालकः अस्ति, सः अपि अस्मान् दृष्ट्वा संस्कृतश्रवण अभ्यासं प्राप्तवान् अस्ति। तर्हि एतत्तु अस्माकम् इदानीं व्यपगतं संस्कृतं कठिनं। तर्हि अस्माकम् एकः भावः उत्पन्नः अस्ति, संस्कृतं कीदृशं? संस्कृतं सरलं। सर्वेषां मनसि आगतमस्ति संस्कृतं सरलं, किन्तु अस्माकं लज्जा अस्ति। वयं संस्कृतेन व्यवहारं कुर्मः, तदा अस्माकं किञ्चित् किमपि वेदनम् अस्मासु आगच्छति। किं वयं दोषं तु कुर्वन्तः न स्मः? किं पापं तु न प्राप्नुवन्तः स्मः? न। यथा एकं दृष्टान्तं वदामि, तेन दृष्टान्तेन वयम् अवगन्तुं शक्नुमः। एकः जनः अस्ति, सः किञ्चिदपि न चलति। एकः जनः अस्ति, सः किञ्चित् चलति। तु द्वयोः मध्ये कः श्रेष्ठः? यः किञ्चित् चलति। तु किञ्चित् चलितवान् इति कारणेन पापं प्राप्तवान् वा? कदापि पापं न भवति। अतः चिन्तयन्तु, वयं संस्कृतमार्गे किञ्चित् अस्माकं जीवनम् अग्रे कृतवन्तः स्मः, चलितुम् आरब्धवन्तः स्मः। अतः वयं यद् वदामः तत्र पापं वयं न प्राप्स्यामः। अस्माकं तद् पुण्यकर्म एव। वयं यत् कुर्वन्तः स्मः तत् पुण्यकर्म एव। अतः
पूर्णं वक्तुं प्रयतामहे किन्तु अल्पं यदि आगच्छति, अल्पं वयं वक्तुं शक्नुमः तर्हि अल्पं संस्कृतेन वदामः, किञ्चित् किञ्चित् संस्कृतेन वदामः। यावत् वयं वक्तुं शक्नुमः तावत् संस्कृतेन वदामः, किन्तु अस्माकं परिष्कारभावम् अस्मासु स्थापयामः। तदर्थम् एकेन शब्देन यदि वयम् एतद् विवरणं वदामः, तद् विवरणं भवितुमर्हति धारा प्रवाहिता। किं भवितुमर्हति? धारा प्रवाहिता। वयं किं कुर्मः? धारा प्रवाह रूपेण वदामः। अस्माकं भाषायां दोषाः भवन्तु नाम, किन्तु वयं वदिष्यामः। यथा हिंदी भाषया वयं वदामः खलु, कश्चन बालः भवति, लघु बालः, सः बालः हिंदी भाषाम् आरभते, तदा किं करोति? क्रमशः प्रथमचक्रे सः जलं वक्तुं न शक्नोति, तदा किं वदति? मम वदति। बाबा इति वक्तुं, पितामह इति वक्तुं न शक्नोति, तो बा वदति। एकम् एकं शब्दम् उक्त्वा अनन्तरं सः पूर्णं वदति। इदानीं किं जातमस्ति? अस्माकं वयः कारणेन, भिन्न भिन्न कारणैः वयं यत् किमपि वदामः अस्माकम् उच्चारणं न आयाति, अस्माकं मुखात् शब्दः न निर्गच्छन्ति, किन्तु चिन्ता न कर्तव्या, वयं धाराप्रवाह रूपेण वदामः। अत्र विषयद्वयं सर्वदा अस्माकं मनसि भवतु। एकमस्ति धाराप्रवाहिता कदा आगच्छति? यदा वयं धैर्यं धरामः। किं कुर्मः? धैर्यं धरामः। अहं वक्तुं न शक्नोमि, मम मुखात् शब्दाः न निर्गच्छन्ति, अस्तु त्यजामि, हिन्द्या वदामि। मम सखी एव अस्ति, तर्हि अहं सख्या साकं हिन्द्या एव भाषणं करोमि। एवं व्यवहारः यदा अस्माकं मनसि आगच्छति, धैर्यं वयं त्यजामः, तदा अस्माकं भाषाज्ञानं न भवति, भाषा नागमिष्यति। यतः किमस्ति? भाषाया परिभाषा एव का? भाष्यते अनया सा भाषा, लिख्यते सा भाषा न, भाषा सा यस्याः व्यवहारः क्रियते। तर्हि प्रथमं किमस्ति? धैर्यं धारणीयम्। विलम्बेन वयं भावाभिव्यक्तिं कुर्मः, विलम्बेन विषयम् उपस्थापयामः, किन्तु धैर्यं धरामः, धैर्येण वदामः, शनैः शनैः वदामः। शीघ्रं वदतु, कोऽपि न पश्यति, महोदया नास्ति, हिन्द्या वदतु। यदि वयं धैर्यं त्यक्तवन्तः तर्हि अस्माकं धारा प्रवाहिता कदापि आगन्तुं नार्हति। तर्हि कार्यं किं? धारा प्रवाह रूपेण वदामः, किन्तु धैर्यं धरामः, धैर्यं न त्यजामः। द्वितीयमस्ति संकोच त्यागः। संकोच त्यागः करणीयः। अत्र बहु ज्येष्ठः अस्ति, सः संस्कृतस्य प्राध्यापकः अस्ति, तस्य पुरस्तात् यदि अहं वदामि तर्हि सः मम वञ्चनं तर्जनं करिष्यति, मां किमपि वदिष्यति, मम विषये ज्ञास्यति, अहं न जानामि इति। चिन्ता न कर्तव्या। किं करणीयं? संकोच त्यागः। संकोचः न कर्तव्यः। यदि अहं न जानामि, कश्चन मद्विषये वदति, भवान् न जानाति, तर्हि किं सः दोषं कुर्वन् अस्ति? अस्माकं स्वयं ज्ञानं भवतु, अहं जानामि उत न। अहं न जानामि तर्हि मया परिष्कारः कर्तव्यः, मया ज्ञातव्यं। यदि अहं जानामि तर्हि मया तस्य व्यवहारः कर्तव्यः। सा च व्यवहारः कदा आगमिष्यति? यदा वयं वदिष्यामः, यदा वयं व्यवहारं करिष्यामः। यदि वयं व्यवहारं न करिष्यामः तर्हि कदापि भाषाभ्यासः धारा प्रवाहिता आगन्तुं नार्हति। तर्हि धारा प्रवाहिता आनेतव्या। तर्हि कार्यद्वयं कर्तव्यं। किं किम्? एकं तु संकोच त्यागः, द्वितीयमस्ति धैर्यधारणम्। एतद्द्वयं वयं करिष्यामः, धैर्यं धरामः, किञ्चित् कालं तिष्ठामः। अहं कर्तुं न शक्नोमि, एतादृशं किमपि कार्यं नास्ति।
एतादृशं किमपि कार्यं नास्ति यद् अहं कर्तुं न शक्नोमि, अहं सर्वं साधयितुं शक्नोमि, मयि सामर्थ्यम् अस्ति। किन्तु एका पंक्ति अस्ति खलु, वयं वदामः क्रिया सिद्धिः सत्त्वे भवति महतां नोपकरणे। उपकरणानि महान्ति सन्ति, किन्तु वयं श्रमं न कुर्मः, वयं परिश्रमं न कुर्मः, वयं अस्माकं लक्ष्यं न साधयामः, तर्हि क्रिया सिद्धिः भवितुं नार्हति। तर्हि क्रिया सिद्धि निमित्तम् अस्माभिः किं करणीयं? श्रमः करणीयः, अस्माकं संकल्पः परिपालनीयः। यदि वयं संकल्पं परिपालयामः, देहं वा पातेयं कार्यं वा साधयेयम्। अहम् एतत् शरीरं समापयिष्यामि, किन्तु मत् कार्यं न त्यक्ष्यामि। वेदमन्त्रस्य घोषा अस्ति, अयं मे हस्तो भगवान्। अयं मम हस्ता दक्षिणहस्ता कीदृशा वर्तते? भगवान् अस्ति। भगवान् अस्ति इत्युक्ते वयं यत् कर्तुम् इच्छामः अनेन हस्तेन कर्तुं शक्नुमः। तो अयं मे हस्तः कीदृशः वर्तते? भगवान् अस्ति। और अयं वामहस्तः भगवत्तरः इत्युक्ते भगवतः अपेक्षया अपि श्रेष्ठः अस्ति। भगवतः अपेक्षया अपि अयं मे हस्तः भगवत्तरः। अहं यदि अनेन हस्तेन किमपि विधास्यामि, तर्हि अस्मिन् हस्ते तस्य फलं प्राप्स्यामि। मया यत् क्रियते तस्य फलं मया अनेन हस्तेन प्राप्तव्यमस्ति। एवं विचिन्त्य उत्तमानि कार्याणि अस्माभिः कर्तव्यानि सन्ति। तत्र अस्माकं भाषादृष्ट्या यदि वयं विचारयामः, तर्हि अस्माभिः धाराप्रवाहरूपेण वक्तव्यम्, निरन्तरं वक्तव्यम्। यदि कश्चनापि न लभ्यते, समाजे कोऽपि नास्ति, अहं मद्गृहम् आगतः, कथं संस्कृतेन वदेयं, तर्हि भवतः प्रकोष्ठे यत्किमपि अस्ति, यानि वस्तूनि सन्ति, तैः साकं संस्कृतेन व्यवहरतु। भवतां संस्कृतं रक्षितं भविष्यति। शुद्धता विषये कदापि चिन्तनं न कर्तव्यम्। अहम् अशुद्धं वदनस्मि, शुद्धं वदनस्मि। प्रथम सोपानमेव अस्ति, वयं धाराप्रवाहरूपेण वदामः। अर्धं यत्किमपि आगच्छति, शुद्धम् अशुद्धं वा तद् वदामः। तदा द्वितीयं सोपानं भवति शुद्धता। यदि वयं धाराप्रवाहरूपेण वक्तुं शक्नुमः, तदा वयं विचारयामः शुद्धता विषये। मया चिन्तनीयं नास्ति इदानीम् अग्रे मया किं वक्तव्यं। बालः कदापि पठति, लघुबालः यः भवति सः अध्ययनं कृत्वा आगच्छति, कदापि अध्ययनं न करोति, किन्तु तं पृच्छामः, सः शुद्धं न वदति। बालः शुद्धं वदति। वयं वाक्यानि पृच्छामः, बालः वाक्यानि शुद्धानि वदति, शुद्धतया व्यवहारं करोति। कथं सः शुद्धतया व्यवहारं करोति? यतः सः वदति। अस्माभिरपि प्रथमस्तरे धारा प्रवाहिता आनेतव्या। अहं धारा प्रवाहरूपेण वदनस्मि उत न। द्वितीयमस्ति शुद्धता। शुद्धता निमित्तं वयं बहुधा विचारं करिष्यामः। प्रथमः स्तरः भवति शुद्धता निमित्तं वयम् अस्मद्विषये चिन्तनं करिष्यामः। मम स्तरः कः? अहं कुत्र अस्मि? मम के दोषः? प्रथमं शुद्धतां वयम् अस्माकं जीवने आनेतुम् इच्छामः, शुद्धं वक्तुम् इच्छामः, तर्हि प्रथमं किं कुर्मः? मम लोपाः के? मम दोषाः के? अहं किं रूपाणि न जानामि वा? अस्तु, न जानामि, तर्हि मया रूपाभ्यासः कर्तव्यः। एकमेकं वाक्यम् अहं पठिष्यामि, वदिष्यामि, तद्वद् वाक्यानि अन्यानि अन्यानि वदिष्यामि। तर्हि प्रथमं किम् अस्ति? यद् न जानामि मम दोषः कः? गुर्जरे एका सूक्तिः अस्ति, अस्माभिः यद् ज्ञायते तद् दर्शनीयम्, यद् न ज्ञायते तद् लोपनीयम्। यद् ज्ञायते तद् दर्शनीयम्, यद् न ज्ञायते तद् लोपनीयम्। यदि वयं यद् न ज्ञायते तद् दर्शयामः, तदा अस्माकम् अपकीर्तिः। तो
तो अस्माभिः आदौ किं दर्शनीयम्? अहम् एतत् जानामि, मया एतत् ज्ञायते। तो पूर्वं वयं यत् जानीमः तत् दर्शयामः, तदनन्तरम् अस्माकं दृष्टिः कुत्र भवेत्? अहं किं न जानामि, तस्य परिष्कारानिमित्तम्, तदा वयं शुद्धताम् आनेतुं शक्नुमः। तो शब्दरूपाणि यदि अहं न जानामि, शब्दरूपेषु मम कष्टमस्ति, तो शब्दरूपाणां वयं परिष्कारं कारयामः, शब्दरूपाणां पारायणं कुर्मः। तदर्थम् उक्तमस्ति आवृत्तिः सर्वशास्त्राणां बोधादपि गरीयसी। वयं यदि शास्त्राणाम् आवृत्तिं कुर्मः, प्रतिनित्यं पठामः, शब्दान्, शब्दरूपाणि धातुरूपाणि यदि प्रतिनित्यं वयं पठामः, प्रातः काले उत्थाय सर्वादौ अस्माकं नित्यकर्म भवेत्, वयं पठिष्यामः, तदा अवश्यं शनैः शनैः वयं शुद्धतया भाषणं कर्तुं प्रभविष्यामः, वयं शुद्धतया वक्तुं शक्ष्यामः। यदि वयं चिन्तयामः अस्माकं दोषः कः, वयं कदापि न वदामः, तदा कदापि भवितुं नार्हति। यतः प्रथमं सोपानम् अस्माभिः सदा पालनीयं। प्रथमं सोपानं किं? धारा प्रवाहिता। तद्भवन्तः स्मरन्तु, अहं वारं वारं पृच्छामि, प्रथमं सोपानं किं? धारा प्रवाहिता। तो धारा प्रवाहिता तदा एव आगच्छति यदा वयं वदन्तः भवामः, सर्वदा वयं वदन्तः भवामः। यदा कदापि वयं त्यजामः तर्हि धारा प्रवाहिता आगन्तुं नार्हति। पुनः शुद्धता विषये चिन्तनम्, अहं किं न जानामि, किं वा जानामि। यत् जानामि तस्य अग्रे उपस्थापनं करोमि, यन्न जानामि तदर्थं प्रातः पारायणं करोमि। प्रातः शब्दरूपाणां धातुरूपाणां यत्किमपि अस्ति तस्य व्यवहारे आनेनाय अहम् अभ्यासं करोमि। अतः बहुधा उच्यते किं कर्तव्यं संस्कृत भाषा अभ्यासाय, तदा उच्यते अभ्यासः अभ्यासः अभ्यासः, अन्यत् किमपि नहीं। अभ्यासं करोतु। वदत जनः न लभ्यते तर्हि यद् गृहे विद्यमानमस्ति तेन साकं संस्कृतेन वदतु, तदा वयम् अस्माकं भाषाम् उत्कृष्टां कर्तुं शक्नुमः। वयम् उपन्यासान् पठामः, ग्रन्थान् पठामः, ग्रन्थानाम् अध्ययनद्वारा अपि अस्माकं भाषां साधयितुं शक्नुमः, शुद्धताम् आनेतुं शक्नुमः। ये देहल्यां सज्जतां कुर्वन्ति, जानन्ति ते कथं सज्जतां कुर्वन्ति? ते एकं समाचारपत्रं प्रतिनित्यं पठन्ति, वार्तापत्रं ते पठन्ति। वार्तापत्रे शब्दाः भवन्ति, शब्दान् लिखन्ति। प्रतिनित्यं वार्तापत्रतः 10 शब्दान् लिखन्ति। 10 शब्दान् विलिख्य तेषां शब्दानां पूर्णं विवरणं किम् इति प्रतिनित्यं पश्यन्ति, प्रतिनित्यं पश्यन्ति। 10 शब्दान् गृह्णन्ति। ये देहल्यां प्रशासनिक सेवायै सज्जतां कुर्वन्ति, तैः साकम् अहं किञ्चित् भ्रमितवान्, गतवान्, तदा मया ज्ञातं ते 20 शब्दान् लिखन्ति। तेषां विवरणं प्रतिनित्यं नेट् द्वारा अथवा ज्येष्ठ शिक्षक द्वारा पश्यन्ति, पृच्छन्ति। तदा तेषां 10-20 शब्दानां प्रतिदिनं ज्ञानं भवति। अयं शब्दः कस्मिन् अर्थे उपयुज्यते, एतस्य पूर्णं विवरणं किम्, किमर्थं लघुशब्दः समाचारपत्रे दत्तः, तेन तेषां शनैः पूर्णज्ञानं भवति। एकं दिनं तादृशम् आगच्छति यस्मिन् दिने कस्यनापि तस्मिन् विषये पृच्छति। यथा किं भवति, समाचारपत्राणि वयं पश्यामः तदा ते एव शब्दाः प्रतिनित्यम् आगच्छन्ति प्रायः, किन्तु तेषु ते 20 शब्दान् परिचिन्वन्ति, 20 शब्दान् लिखन्ति, तान् पठन्ति, तेषां विषये विवरणं किञ्चित् किञ्चित् लिखन्ति। तद्वत् अस्माभिः किं कर्तव्यं? शब्दकोशानाम् अध्ययनं कर्तव्यम्, अस्माभिः ग्रन्थानाम् अध्ययनं कर्तव्यम्, अस्माभिः अनुवादग्रन्थानां पठनं कर्तव्यम्। अनुवादग्रन्थान् वयं पठामः, ततः प्रतिनित्यं 5 शब्दान् लिखामः, तेषां 5 शब्दानां प्रयोगं कुर्मः। इदानीम् एकः ग्रन्थः आगच्छति, सम्भाषणसन्देशः पत्रिका अस्ति, पत्रिकायां शब्दविचारः अपि भवति।
यदि पंच शब्दान् 10 शब्दान् प्रतिनित्यं वयं पश्यामः परिशीलयामः। इदानीं पश्यन्तु संस्कृते किमस्ति, एकं कर्तृपदमस्ति, एका क्रिया अस्ति, एकं कर्म अस्ति, त्रयमेव अस्ति। एतत् त्रयस्य अस्माकं यदि ज्ञानं जातं तदा किम् अपेक्षितं भाषणं कर्तुं? वस्तूनां ज्ञानम् अपेक्षितम्। एतस्य नाम किम्? यदि संस्कृतेन वयं भाषणं कर्तुम् इच्छामः तर्हि एतत् किम् उच्यते, एतत् किम् उच्यते, एतत् किम् उच्यते, एतत् सर्वस्य विषये ज्ञानं कर्तव्यम्। तद् ज्ञानं कुतः आगमिष्यति? तद् ज्ञानं वयं कुतः प्राप्तुं शक्नुमः? इदानीं सः रोटिकां खादति, रोटिका संस्कृतेन का भवति इति न जानाति, तो सः भिन्नं शब्दम् भिन्न शब्दस्य उपयोगं करिष्यति। तदा किं कर्तव्यम् अस्माभिः? शब्द संपत् एतद् भिन्न भिन्न उपन्यासानाम् अध्ययनं कर्तव्यम्। तदा वयं शुद्धताम् आनेतुं शक्नुमः, शुद्धतया व्यवहारं कर्तुं शक्नुमः। यदि वयम् एवं न कुर्मः तर्हि वयं शुद्धताम् आनेतुं न शक्नुमः। तदर्थम् अन्यन्य प्रयोगान् अपि वयं कर्तुं प्रभवामः। यतः ते प्रयोगाः के भवितुमर्हन्ति, तत्र वयं व्याकरणस्य अध्ययनं कर्तुं शक्नुमः। यदि वयं शुद्धताम् आनेतुम् इच्छामः, द्वितीयस्तरः कः? शुद्धता। शुद्धता निमित्तं बहु अधिक अध्ययनस्य अपेक्षा नास्ति। केवलं 20 धातून् वयं सम्यक् रटामः। कति धातून्? 20 धातून् केवलं। तेषां सम्यक् प्रयोगम् अवगच्छामः, वस्तूनि अवगच्छामः, तदा वयं प्रथमस्तरे अस्माकं व्यवहारे शुद्धताम् आनेतुं शक्नुमः। शुद्धता, अस्माकं शुद्धता, भाषा शुद्धता जाता, तदा वयं कस्यचिदपि पुरस्तात् सम्यक्तया वक्तुं शक्नुमः। नो चेत् अस्माकं सर्वदा कष्टं भविष्यति, किं वदेयं, कथं वदेयं, शुद्धं वा अशुद्धं वा। किन्तु भवता ज्ञानम् अस्ति, भवान् प्रतिनित्यम् अध्ययनं करोति, पुस्तकानि पठति, उपन्यासग्रन्थान् पठति, पत्रपत्रिकाः संस्कृतस्य पठति, तदा भवता स्पष्टः प्रतिपत्तिः भवति, स्पष्टा व्युत्पत्तिः भवति, भवान् विषयम् अवगन्तुं शक्नोति। नो चेत् अपरः कश्चनापि मार्गः शुद्धता निमित्तं नास्ति। तदर्थं भवान् सन्धिं पठतु, समासं पठतु, कारकं पठतु, तद्धितं पठतु, कृदन्तं पठतु। एते सर्वेपि क्रमशः विषयाः, लघु लघु विषयाः द्रष्टव्याः। ते विषयाः बहु कठिनाः न। काठिन्यं कदा भवति? यदा वयं तान् विषयान् एते अवगन्तुं न शक्याः। यदा एवं विचिन्त्य विषयं गृह्णीमः तदा विषयाः न अवगम्यन्ते। बहु सरलमस्ति, वयं पश्यामः, वयं पठामः, परिशीलयामः। एवं कृत्वा यदि विषयान् वयं परिशीलयामः, लघूनि लघूनि पुस्तकानि सन्ति, संस्कृतभारत्या भवन्तः दृष्टवन्तः स्युः, तानि पुस्तकानि भवन्तः पठन्तु। सन्धिपुस्तकं, कारकपुस्तकं, णत्वनिजन्तपुस्तकं, लघूनि लघूनि पुस्तकानि सन्ति। तानि पठित्वा वयम् अस्माकं विकासं कर्तुं शक्नुमः। आरम्भतः अन्तपर्यन्तं वयं शुद्धताम् अस्माकं व्यवहारे आनेतुं शक्नुमः। शुद्धता चिन्त्यताम् अस्माकं व्यवहारे आगता, वयं शुद्धं वक्तुं शक्नुमः। ततः परम् अस्माभिः किं कर्तव्यमस्ति? शब्द संपत्तेः वर्धनं करणीयम्। तृतीयं सोपानं किमस्ति? शब्द संपत्तेः वर्धनम्। शब्द संपत्तिः वयं किं कुर्मः? प्रथमस्तरे एव बहु कठिनं वक्तुम् इच्छामः। प्रथमस्तरे यदानीम् आरब्धवन्तः तु सर्वस्य ज्ञानम् एकस्मिन् दिने भवितुमर्हति वा? वयं किं चिन्तयामः? सर्वम् एकस्मिन् एव दिने वयं ज्ञातुम् इच्छामः, तो सर्वम् अपि एकस्मिन् दिने भवितुं न शक्यते। तदर्थं किं करणीयमस्ति? अस्माभिः शब्द संपत्तेः वर्धनं करणीयम्। शब्दाः लेखनीयाः, भिन्नाः भिन्नाः शब्दाः, तेषां भिन्नानां शब्दानां परिष्कारः चिन्तनीयः, तेषाम् अभ्यासः करणीयः। एकं शब्दं स्वीकरोतु, तस्य शब्दस्य 7 विभक्तिषु अभ्यासं करोतु। एकं शब्दं स्वीकृत्य कमपि
इदानीं चिन्त्यताम्, एकं वाक्यमस्ति, रामः सुन्दरः बालकः, एतावदेव अस्ति। तो रामः सुन्दरः बालकः, तो सुन्दरं बालकं रामं पश्यामि। पश्यन्तु, रामः सुन्दरः बालकः, एतस्य द्वितीयायां प्रयोगः करणीयः, सुन्दरं बालकं रामं पश्यामि। पुनः तृतीयायां प्रयोगः करणीयः, सुन्दरेण बालकेन रामेण सह गच्छामि। तृतीयायां प्रयोगः करणीयः। पुनः चतुर्थ्यां प्रयोगः कर्तव्यः। कः प्रयोगः भविष्यति चतुर्थ्यां? सुन्दराय बालकाय रामाय मोदकं ददामि, धनं ददामि। पंचम्यां प्रयोगः करणीयः, हाँ, एवं कृत्वा अस्माभिः किं कर्तव्यमस्ति? प्रत्येकम् एकमेकं पदं स्वीकृत्य वयम् अभ्यासं कुर्मः। यदि वयम् अभ्यासं करिष्यामः तर्हि अस्माकं भाषा शुद्धा भविष्यति उत न, अस्माकं शब्दसम्पत्तिः वर्धिष्यते उत न। पुनः समान शब्दानाम् अभ्यासं कुर्मः वयम्। इदानीं पश्यन्तु, अनीयर प्रत्यान्त शब्दानां सर्वेषाम् अभ्यासं कुर्मः। पठनीयं, गमनीयं, खादनीयम्। इदानीं 15 शब्दानाम् अभ्यासं कुर्मः, तो शब्दसम्पत्तेः वर्धनं भविष्यति उत न? भविष्यति। तो तेन अयं किं कुर्मः? अस्माकं शब्दसम्पत्तिं वर्धयितुम् इच्छामः, तो एकस्य शब्दस्य अभ्यासं प्रतिनित्यं कुर्मः। 5 शब्दानाम् अभ्यासं प्रतिनित्यं कुर्मः। तदर्थम् एकः अभ्यासः अस्ति, लिङ्गान्वेषणम्। शब्दसम्पत्तेः वर्धनं कथं भविष्यति? लिङ्गान् कथं कर्तुं शक्नुमः? इदानीं पश्यन्तु, शब्दः अस्ति राशिशब्दः। राशिशब्दः कीदृशः? अन्तिमवर्णः कः? स्त्रीलिङ्ग शब्दः, पुल्लिङ्ग शब्दः? पुल्लिङ्ग शब्दः। हाँ, केचन वदन्ति स्त्रीलिङ्ग शब्दः, केचन वदन्ति पुल्लिङ्ग शब्दः। अहं किमपि न वदामि, भवन्तः अन्विष्यन्तु कः शब्दः। स्त्रीलिङ्ग शब्दः, स्त्रीलिङ्ग नास्ति, अस्ति अथवा पश्यन्तु एकवारं शब्दकोशं। विधि शब्दः अस्ति, विधि शब्दः। विधि शब्दः कस्मिन् लिङ्गे अस्ति? ये कैसी विधि है? तो कस्मिन् लिङ्गे अस्ति? पुल्लिङ्गे स्त्रीलिङ्गे? पुल्लिङ्गे अस्ति। शब्दानां लिङ्ग निर्धारणं पूर्वं परिशीलयामः। शब्दकोशानां बलेन इदानीम् अस्ति, दंपती गच्छति, शुद्धम् अशुद्धम्? किं भवेत्? दंपती, हाँ। पुनः वचनं परिशीलयामः। वचनं किम्? पूर्वं किं पश्यामः? लिङ्गम्। अयं शब्दः कस्मिन् लिङ्गे उपयुज्यते? शब्दसम्पत्तिवर्धनाय क्रमं वदामि। प्रथमं किं पश्यामः? लिङ्गं किम्? ततः परं किं पश्यामः? वचनं किम्? पुनः किं पश्यामः? वचनं वयं दृष्टवन्तः, वचनं एतदस्ति। पुनः तस्य रूपाणि कुत्र कुत्र भवन्ति? तस्य रूपाणि कथं भवन्ति? कुत्र कुत्र तस्य रूपाणि भवन्ति? तर्हि किं पश्यामः वयं? रूपाणि पश्यामः। यथा पश्यन्तु, संख्या शब्दः अस्ति, 20 शब्दः। तो पश्यन्तु, विशेष्य विशेषण भावं वयं जानीमः। किं भवति तत्र? विशेष्याधारेण विशेष्यं विशेषणं भवति। विशेष्याधारेण विशेषणं भवति। उत्तमः घटः, उत्तमा बालिका, उत्तमं पत्रम्, उत्तमं पत्रम्। इदानीं बहुवचने यदि कुर्मः तदा उत्तमाः बालकाः, उत्तमाः घटः, बहुवचने भविष्यति। किन्तु संख्या शब्दस्य यदा वयं विचारयामः तदा किं भविष्यति? तदा भेदः भविष्यति।
किं भविष्यति? संख्या विंशतिः विंशतयः बालकाः अथवा विंशतिः बालकाः। यतः समान विभक्तिकत्वमत्र न संगच्छते, समान विभक्तिकत्वमत्र न भविष्यति। किमर्थं न भविष्यति अत्र समान विभक्तिकत्वम्? किं प्रयोजनमस्ति अत्र समान विभक्तिकत्वं न भवति? यतः नियमः अस्ति विंशताद्य सदैकत्वम्। विंशतेः परं या कापि संख्या भवति तत्र एकवचनं भवति। तो विंशतिः विंशतिं विंशत्या विंशतेः विंशतये विंशतेः विंशतेः विंशतौ एवं रूपाणि भविष्यन्ति एकवचने। तो एतत् किं ज्ञातव्यम् अस्माभिः? तेषां रूपाणि अवगन्तव्यानि। शब्द संपत्तिं वयं यदि वर्धयितुम् इच्छामः, तस्याः प्रयोगं कर्तुम् इच्छामः, तदर्थं वयं किं करिष्यामः? पूर्वं लिङ्गं परिशीलयामः। स्वयमेव शब्दान् लिखतु। इदानीं पश्यतु, वह व्यक्ति जाता है, परन्तु संस्कृतेन व्यक्ति शब्दः कीदृशः वर्तते? व्यक्ति शब्दः कीदृशः वर्तते संस्कृतेन? पुल्लिङ्गे स्त्रीलिङ्गे? संस्कृते स्त्रीलिङ्गे अस्ति। व्यक्ति शब्दः स्त्रीलिङ्गे अस्ति, पुल्लिङ्गे नास्ति। एकमेकं शब्दं वयं परिशीलयामः। ये तो आपकी महानता इति वयं वदामः खलु। महानता हिन्द्यां वयं सम्यक् व्यवहारं कुर्मः। पत्रपत्रिकासु महानता शब्दः लिख्यते, लभ्यते च, किन्तु अस्ति वा महानता शब्दः? अस्ति उत न? वदन्तु। महानता, महानता शब्दः नास्ति, संस्कृतेन शुद्धः नास्ति। कः शब्दः अस्ति? महत्ता। कः शब्दः अस्ति? महत्ता अथवा महत्त्वं। कः शब्दः अस्ति? महत्त्वं शब्दः अस्ति। महानता शब्दः हिंदी प्रभावेण अस्ति, किन्तु संस्कृतेन। तर्हि वयं किं कुर्मः? एतान् शब्दान् ज्ञातुं प्रतिनित्यं शब्दकोशं परिशीलयामः। किं भविष्यति? अस्माकं शब्दसम्पत्तेः वर्धनं भविष्यति। तदर्थम् एकः अपरः प्रक्रमः। इदानीं शब्दकोशं यदा वयं परिशीलयामः, तो शब्दकोशे सर्वेपि शब्दाः भवन्ति वा? सर्वेपि शब्दाः, आधुनिक शब्दाः तु शब्दकोशेषु न सन्ति। एतदस्ति खलु, अहं यत्र स्थित्वा भाषणं कुर्वन् अस्मि, शब्दकोशे अयं शब्दः कदाचित् न लभ्येत। किन्तु ये शब्दाः न सन्ति, तेषां विषये किम्? तो तेषां मिलित्वा शब्दचर्चनम्। इदानीं ऑनलाइन शब्दः अस्ति। ऑनलाइन, तो ऑनलाइन शब्द निमित्तं संस्कृतस्य कः शब्दः? बहवः शब्दाः तादृशाः लभ्यन्ते। संस्कृतेन कः शब्दः भवेत्? तस्य अस्ति सद्यस्क रूपेण। कः शब्दः अस्ति? सद्यस्क। इदानीं तत्तु केनापि सः शब्दः रचनीयः। यदि वयं शब्दं न रचयामः, तर्हि शब्दस्य व्यवहारः भवितुं नार्हति। यथा बहवः शब्दाः न लभ्यन्ते। प्राचीनकाले यन्न आसीत् तन्नास्ति, तर्हि किं? संस्कृते सामर्थ्यं नास्ति। वयं संस्कृतेन व्युत्पत्ति आधारित शब्दस्य अर्थं शब्दं निर्मातुं शक्नुमः। यस्य यथा व्युत्पत्तिः अस्ति, शब्दं श्रुत्वा अर्थस्य झटिति स्फुरणं भवेत्, तादृश शब्दान् निर्मातुं शक्नुमः व्याकरण ज्ञान बलेन। तदर्थं किं कर्तव्यं भविष्यति? वयं स्वयमेव एकं समूहं कुर्मः, तदा अस्माकं भाषा सद्यः कालिकी भवति, पुनः अस्माकं ज्ञानपूरिका भवति। वयम् आङ्ग्लशब्दान् प्रयुञ्ज्महे, तदा जनाः अस्मान् आक्षिपन्ति, एते सामान्यं वदन्ति। किन्तु वयं किञ्चित् कुर्मः, लघु लघु शब्दानां संस्कृतं चिन्तयामः,
पञ्चजनाः मिलित्वा वयमेव स्वयं पुनः कुत्रचित् लिखामः, केनं कमपि ज्येष्ठं पृष्ट्वा परिष्कारं कारयामः, तदा वयं किं कर्तुं शक्नुमः? तस्य नूतनशब्दस्य समाजे प्रयोगं कारयितुं शक्नुमः। तो भाषायाः तृतीयं सोपानं भवति शब्दसम्पत्तिः। किमस्ति? शब्दसम्पत्तिः। चतुर्थं सोपानं भवति शैली। चतुर्थमस्ति शैली सम्पादनम्। शैली सम्पादनम् इत्यस्य अर्थः कः? यदि वयं भाषाम् अवगन्तुम् इच्छामः तो बहु महत्वपूर्णः विषयः अस्ति शैली कथमस्ति। भवन्तः जानन्ति बाणभट्टः कादम्बरीं लिखितवान्। श्रुतवन्तः वा कथां? बाणभट्टः कादम्बरीं लिखितवान्। तो बाणभट्टस्य पुत्रद्वयं, तस्य अन्तकालः आगतः। सः पुत्रौ पृष्टवान्। एकः पुत्रः वैयाकरणः, व्याकरणमधीते, एकः पुत्रः साहित्यमधीते। द्वौ पुत्रौ, द्वौ अपि आहूय पृष्टवान्, अहं प्रायः दिवङ्गतः स्याम्, इदानीं मद्ग्रन्थं कः अग्रे सम्पूर्णं करिष्यति? अतः परीक्षां स्वीकृतवान् द्वयोः अपि पुत्रयोः। एकः व्याकरणमधीते स्म, एकः साहित्यं। व्याकरणं यः अधीते स्म तं पृष्टवान्। सः एकं वाक्यम् उक्तवान्, घर के सामने सूखा वृक्ष है इति हिंदी आसीत्। तो सः उक्तवान्, यः व्याकरणम् अधीते स्म, शुष्कः वृक्षः तिष्ठत्यग्रे, शुष्कः वृक्षः तिष्ठत्यग्रे इति संस्कृतं कृतवान्। शुद्धमस्ति अशुद्धमस्ति? शुष्कः वृक्षः तिष्ठत्यग्रे, शुद्धमेव अस्ति, अशुद्धं नास्ति किमपि। किन्तु एषा तु कादम्बरीं तथा लिखितवान् अस्ति, पृष्ठत्रये एकमेव वाक्यं चलति, तथा समासान्तशैली अस्ति। किन्तु साहित्यिकं पुत्रं पृष्टवान्, एतस्य संस्कृत अनुवादं वदतु। तु सः वदति, नीरस तरुवर विलसत्यग्रे। किं वदति? नीरस तरुवर पुरतः, विलसति पुरतः। इदानीं पश्यन्तु, शुद्धम् उभयमपि अस्ति, किन्तु एकत्र किमस्ति? माधुर्यमस्ति। एकं कर्णप्रियमस्ति, एकं कर्णकटुः अस्ति। एकस्य श्रवणेन तथा आनन्दः न जायमानः अस्ति, तदा सः अत्यन्तम् आनन्दितः सन् आलिङ्गनं कृतवान् तस्य स्वकीयस्य पुत्रस्य। उक्तवान्, भवते अहं मदीयम् एतत् न्यासं ददतस्मि, भवान् एतस्य पूर्णं करोतु। तो एतत् किमस्ति? शैली सम्पादनम्। भाषायाः अनेकानि सोपानानि वर्तन्ते, तत्र शैली सम्पादनमस्ति अत्यन्तं महत्वभूतम्। यः कस्यनापि स्वकीयेन लेखेन सन्तुष्टः भवति, स्वकीयेन भाषणेन सन्तुष्टः भवति, स्वकीयेन व्यवहारेण सम्भाषणेन सन्तुष्टः भवति, सः कदापि शैली सम्पादनं कर्तुं न शक्नोति। यः शैलीं सम्पादयितुम् इच्छति, तेन कदापि संस्कृत जिज्ञासुना सन्तुष्टेन न भाव्यम्। तेन निरन्तर श्रमः करणीयः। एकं वाक्यं लिखेत्, तस्य वाक्यस्य 15 वाक्यानि चिन्तयेत्। एकं लघुवाक्यं लिखेत्, तस्य लघुवाक्यस्य कति वाक्यानि चिन्तयेत्? 15 वाक्यानि चिन्तयेत्। तेषु 15 वाक्येषु उत्तमं वाक्यं किम्? चयनं कुर्यात्, तस्य चितस्य वाक्यस्य प्रयोगं कुर्यात्। यदि एवं सः प्रयोगं करिष्यति, तदा तस्य शैली सम्पादनं भविष्यति। सः उत्कृष्टतया व्यवहारं कर्तुं शक्ष्यति। तस्य उत्तमः व्यवहारः भवितुम् अर्हति। तो तदर्थं के प्रयत्नाः कर्तुं शक्यन्ते शैली सम्पादन निमित्तं?
तद् वयं चिन्तयामः। एकं वाक्यं लिखित्वा तस्य 10 वाक्यानां लेखनं। किं कर्तव्यं? सर्वादौ एकस्य वाक्यस्य लेखनं कुर्मः, तथैव समान अर्थयुक्तानि वयं 10 वाक्यानि लिखामः। प्रथमं कार्यं। द्वितीयं कार्यमस्ति ग्रन्थानां वाक्यानां व्यवहारे प्रयोगं कुर्मः। द्वितीयं किं कुर्मः? इदानीं पश्यन्तु, ग्रन्थाः सन्ति बहवः। भवान् किमपि न करोतु, भवती किमपि न करोतु, किं करोतु? एकं ग्रन्थं स्वीकरोतु। सर्वदा भवतः हस्ते एकः ग्रन्थः भवेत् और भवान् यथा व्यवहारं करोति तद्वद् व्यवहारम् आश्रित्य तस्मिन् ग्रन्थे यद् वाक्यमस्ति तस्य वाक्यस्य प्रयोगं करोतु। वयं वदामः खलु चलामः, तो ग्रन्थेषु प्रयोगः भवति साधयामः। कः प्रयोगः भवति? साधयामः। चलामः इत्यस्य अर्थे भवति ग्रन्थेषु प्रयोगं यदि पश्यामः वयं, तो भवति साधयामः। तस्य प्रयोगस्य कथं वयम् अस्मद्व्यवहारे आनयनं कुर्मः? किं वदन्ति इति वयं पृच्छामः, तदर्थं ग्रन्थेषु प्रयोगः अस्ति किमिति। कः प्रयोगः अस्ति? किमिति। नाम लघु लघु शब्दान्, ग्रन्थशब्दान् वयं तस्य व्यवहारः सम्यक् नास्ति इति एकं वाक्यं, लघुवाक्यम् अहम् उक्तवान्, तस्य व्यवहारः सम्यक् नास्ति। तदर्थं वयं वक्तुं शक्नुमः तस्य आतङ्कः, तस्य आतङ्कः। एकमेव वाक्यं यदि वयं भिन्न भिन्न प्रकारेण चिन्तयितुम् अस्माकं सामर्थ्यं वर्धयामः, एकं ग्रन्थं, लघुग्रन्थं, सन्धि समासस्य अपेक्षा नास्ति, किन्तु वाक्यविन्यासस्य अपेक्षा अस्ति। यदि वाक्यविन्यासं वयं सहजतया कर्तुं शक्ष्यामः, सरलतया कर्तुं शक्नुमः, ग्रन्थस्य वाक्यानि अस्माकं जीवने आनेतुं शक्नुमः, तेषां व्यवहारं कुर्मः, तदा अस्माकं शैली सम्पादनं भवितुम् अर्हति। वयम् उत्कृष्टतया उत्कृष्टशैल्या सर्वेषाम् अन्तः सर्वेषु च वक्तुं प्रभवामः। ततः परम् एतद् सोपानचतुष्टयम्। पञ्चमसोपानमस्ति प्रतिनित्यं लेखनम्। वयं किं कुर्मः? इदानीं वयं सर्वेपि अत्र अस्माकं शैली सम्पादनाय आगता, अस्माकं संस्कृतभाषां साधयितुम् आगता। तर्हि किं कुर्मः? वयं प्रतिनित्यं लेखनं कुर्मः। तदर्थम् अद्यारभ्य वयं सङ्कल्पं स्वीकुर्मः, प्रतिनित्यं वयम् अधिकं न 5 पङ्क्तिः लेखिष्यामः। प्रतिनित्यं शयनात् पूर्वं, प्रातः काले वयं जागरणं कृतवन्तः, ततः परं सायंकालपर्यन्तं शयनात् पूर्वं कथमपि विकटपरिस्थितिः भवतु नाम वयं किं करिष्यामः? केवलं 5 पङ्क्तिः लेखिष्यामः। बहु अधिकं न, किन्तु 5। तस्य यदि अस्माकं कश्चन ज्येष्ठः अस्ति तस्मै प्रेषयामः फोटो दृष्ट्वा। इदानीं बहु साधनानि सन्ति, अथवा तस्य लेखनं कृत्वा प्रेषयामः, पृच्छामः कमपि ज्येष्ठं, वयं जानीमः सः सम्यक् जानाति, तं पृच्छामः किं मया शुद्धं लिखितं वा? तेन वयं किं साधयितुं शक्नुमः? अस्माकं विकासं कर्तुं शक्नुमः शैलीपर्यन्तं। तर्हि किमस्ति? पञ्चमसोपानं लेखनं। प्रतिनित्यं लेखनं। लेखनं यदि वयं करिष्यामः, तस्य सोपानचतुष्टयं वयं चिन्तयामः। लेखननिमित्तं सोपानचतुष्टयं। प्रथमम् अहं लिखामि, स्वयं लिखतु, ततः परं यः पार्श्वे विद्यमानः अस्ति तं दर्शयतु। वयं कथं दोषान् कुर्मः तद् वयं जानीमः वा? भाषादृष्ट्या वयं कथं दोषान् कुर्मः? वयं पदस्तरे दोषान् कुर्मः।
पदस्तरे। पदस्तरे इत्युक्ते यथा हम एकं शब्दम् उक्तवान् महानता, यदि वयं संस्कृतेन अनुवादं कृतवन्तः तत्र महानता शब्दस्य प्रयोगं कृतवन्तः तर्हि एष दोषः कीदृशः? पदस्तरे दोषः। एकं दोषं कुर्मः वयं वाक्यस्तरे दोषः। संपूर्ण वाक्यम् अस्माकं वाक्यविन्यासः अस्ति, तस्मिन् वाक्यविन्यासे अस्माकं दोषः भवति। सा दोषः कीदृशः भवति? वाक्यस्तरे दोषः। यथा एकम् अहम् उदाहरणं वदामि। तुम और मैं मिलकर शरीर होता है इति हिंदी वाक्यमस्ति। एतस्य हम संस्कृतं वदामि त्वं त्वं अहं मिलित्वा शरीरं भवति। एतद् वाक्यं यदस्ति तद् वाक्यं कीदृश दोषयुक्त वाक्यमस्ति? वाक्यस्तरे दोषः। यतः वाक्यमेव दोषयुक्तमस्ति। अत्र किं भवेत्? अत्र भवेत् लुडन्तं, लुट् प्रत्ययः भवेत्। तव मम मेल। इदानीं पश्यन्तु, वाक्ये पूर्णपरिवर्तनं जायमानमस्ति। त्वान्तस्य स्थाने लुडन्तम् अभवत्, मिलित्वा इत्यस्य स्थाने किम् अभवत्? मेलनेन। अहं स्थाने किम् अभवत्? मम। त्वं स्थाने किम् अभवत्? तव। तर्हि एतादृश दोषः कीदृशः दोषः अस्ति? वाक्यस्तरे दोषः। तो एकः दोषः भवति पदस्तरे दोषः, द्वितीयः दोषः अस्ति वाक्यस्तरे दोषः, तृतीयः दोषः भवति भावस्तरे दोषः। कः? भावस्तरे दोषः कीदृशः भवति? तस्य उदाहरणं वयं पश्यामः। भावस्तरे वयं वदामः अग्निना वृक्षं सिञ्चति। अग्निना वृक्षं सिञ्चति। तो एष दोषः कीदृशः अस्ति? भावगत दोषः अस्ति। किम्? अग्नि वाक्यं शुद्धमस्ति, वाक्यं कीदृशम् अस्ति? वाक्ये दोषः नास्ति, किन्तु भावगत दोषः अस्ति। किम्? अग्नि द्वारा वृक्षं सिञ्चयितुं शक्नोति कि ज्वालयितुं शक्नोति? अयं दोषः अस्ति भावगत दोषः। कीदृश दोषः अस्ति? भावगत दोषः। वयं यदा वाक्यानि लिखामः, गद्यं लिखामः, अनुच्छेदं लिखामः, तर्हि वयं विचारयामः अत्र भावगत दोषः तु नास्ति। इदानीं वयम् अनुच्छेदम् एकं लिखितवन्तः, तस्मिन् अनुच्छेदे परस्पर संबद्धता अस्ति उत न? अस्माकं भावगत दोषः अस्ति उत न इति वयं स्वयं विचारयामः। तो तृतीयं किमस्ति? भावगत दोषः। तृतीयम् अस्ति अस्माकं क्षेत्रीयः दोषः। तृतीयः कः? क्षेत्रीयः दोषः। इदानीं बहूनि पदानि तादृशानि भवन्ति, येषां प्रयोगः कस्मिंश्चित् विशिष्ट क्षेत्रे भवति। इदानीम् एकः शब्दः अस्ति अवकाशः। कः शब्दः? अवकाशः। दक्षिण भारते अयं शब्दः अवसरस्थाने प्रयुज्यते, अवसरः इत्यस्य। तो अस्माकम् अत्र छुट्टी निमित्तम् उपयुज्यते। तो एतस्य शब्दस्य यदि वयं प्रयोगं करिष्यामः व्यवहारे, तदा किं भवेत्? अस्माकं क्षेत्रीय भाषा प्रभाव कारणेन वयं शुद्धमेव लिखन्तः स्मः, किन्तु तत्तक्षेत्रेषु एतस्य क्षेत्रीय भाषा कारणेन दोषः अस्ति। इदानीम् एकः शब्दः अस्ति चकितः शब्दः। कः शब्दः अस्ति? चकितः। हिन्द्यां तु अस्ति चकितः, मैं चकित रह गया। हिन्द्यां तु अस्ति, किन्तु संस्कृतेन सः शब्दः तस्मिन् अर्थे नास्ति। चकितः इति संस्कृतेन अस्ति, तस्य अर्थः दुखी होना। क्रोधः, क्रोधार्थे दुखितार्थे अस्ति चकित शब्दः संस्कृतेन। यदि वयं शब्दकोशे परिशीलयामः तदा तथा लभ्यते। तो अस्माकं तु अर्थभेदः जातः क्षेत्रीय भाषा कारणेन। हिन्द्यां तु सम्यक् एव अस्ति चकिता, ओ बहु चकिता अभवम्, तेषां तान् एव पश्यन् आसम् अहम्, किन्तु सः शब्दः सम्यक् नास्ति, यतः तत्र दोषः अस्ति। तर्हि वयं किं कुर्मः?
तदर्थं कः शब्दः उपयुज्यते तद् पुस्तकानि सन्ति। एकं पुस्तकम् अस्ति, तस्य नाम सूचयन्नस्मि। भवन्तः यदा समयः लभ्येत भवतां पठनकाले तदा पठन्तु। शुद्धिकौमुदी, शुद्धिकौमुदी एकः ग्रन्थः अस्ति, भाषापाकः। तो एतत् पुस्तकद्वयं यदि वयं पठामः तदा अस्माकं ज्ञानं भवितुम् अर्हति। अत्र अस्माकं दोषः अस्ति, अस्माकं क्षेत्रीय व्यवहारकारणेन अस्माकं दोषः आगतः अस्ति। तो वयं किं कुर्मः, लेखनं कुर्मः। लेखनकाले वयं पुनः एकः दोषः अस्ति, वर्तनीगतदोषः। कः दोषः? वर्तनीगतदोषः। वयं वर्तनीं सम्यक् न लिखामः। इदानीं पश्यन्तु, द्वारा शब्दः अस्ति। तो द्वारा शब्दः अत्र वकारः पूर्वमस्ति अथवा दकारः पूर्वमस्ति? पूर्वमस्ति। हाँ, अत्र अकारस्य सम्बन्धः केन साकम् अस्ति? वकारेण दकारेण? हाँ, वकारेण। तो एवं लघु लघु चिह्न शब्दः अस्ति खलु, तत्र नकारः पूर्वमस्ति, हकारः पूर्वं कः वर्णः अस्ति? अर्धजना वदन्ति हकारः, अर्धजना वदन्ति नकारः। हाँ, अकारः केन साकं सम्बद्धः? नकारेण साकं। तो एवं वर्तनीगत दोषः, तत्र मध्ये केचन लिखन्ति चिह्नं, नकारं मध्ये लिखन्ति। तो एवं वर्तनीगत दोषः निवारणीयः, पदस्तरे दोषः निवारणीयः, वाक्यस्तरे दोषः निवारणीयः, पुनः क्षेत्र भाषागत ये दोषाः सन्ति क्षेत्रीय स्तरे, तान् दोषान् लेखने वयं यदि निवारयामः तदा अस्माकं लेखनं सुष्ठु भवति, वयं कविषु अन्तर्भूताः भवितुमर्हामः। किन्तु एतद् एकस्मिन् दिने न भविष्यति। वयं किं चिन्तयामः कि वयं एकस्मिन्नेव दिने लेखकाः भवामः, कदापि भवितुं नार्हति। यः कश्चनापि लेखकः अभवत्, कालिदासमपि पश्यामः, तस्य प्रथमग्रन्थान् पश्यामः, आदिमग्रन्थान्, तदा ते ग्रन्थाः तथा उत्कृष्टशैल्या न सन्ति यथा विज्ञानशाकुन्तलं मेघदूतः अस्ति। मालविकाग्निमित्रं पश्यामः, तादृशशैली नास्ति। यथा यथा वयम् अग्रे गच्छामः, यथा यथा श्रमं कुर्मः, यथा यथा परिश्रमं कुर्मः, तथा तथा अस्माकं शैली सम्पादनं भवति, अस्माकं लेखनं प्रौढं भवति, लेखनम् उत्कृष्टं भवति, सर्वग्राह्यं भवति, चतुर्विध दोषशून्यं भवति। एतद् दोषान् उक्तवान् खलु। यदा यदा लिखामः, कश्चन परिशीलकः, कश्चन आचार्यः अस्मान् बोधयिष्यति अस्माकं ग्रन्थं दृष्ट्वा, तदा वयं विकासं प्राप्नुमः। किन्तु यः दोषं करोति सः एव अग्रे गच्छति। यः दोषं करोति तदा भवान् जानातु, अहं किञ्चित् कुर्वन् अस्मि, अहम् अवगच्छन् अस्मि, अहं पठन् अस्मि, संस्कृतमार्गे अग्रे गच्छन् अस्मि। दोषाः भवेयुः, तदर्थम् अस्माभिः सज्जैभाव्यं। तर्हि भाषायाः यदि अस्माभिः उत्तमत्वं साधनीयं तर्हि अस्माकं जीवने 4 सोपानानि सर्वदा धारणीयानि सन्ति। तानि एकवारं पुनः स्मार्य विषयं समापयामि। प्रथमं धारा प्रवाहिता, तथा परं शुद्धता, तथा परं शब्द संपत्तिः, ततः परं शैली, तथा परं लेखनं, प्रत्यहं लेखनम्। अद्यारभ्य संकल्पः स्वीकरणीयः। एतद् श्रवणविषयः न, 5 पङ्क्तिः लेखिष्यामि। महोदय द्रक्ष्यन्ति, अहम् उक्तवान्, इदानीम् एते पश्यन्ति भवन्तः लिखन्तः सन्ति उत न। 5 पङ्क्तिः वयं प्रतिनित्यं लिखामः। यदि लेखिष्यामः अस्माकं विकासं वयं स्वयं द्रष्टुं शक्नुमः। वयमेव लिखितवन्तः इति अस्माकं ज्ञानं न भविष्यति। कदाचित् अस्माकं लेखं पठित्वा वयमेव तथा आनन्दिताः भविष्यामः, इयं कृति किं मम? एतादृश सामर्थ्यम् उत्पादयितुम् अस्माभिः निरन्तरश्रमः साधनीयः, कश्चन सङ्कल्पः स्वीकरणीयः। एतत् सोपानचतुष्टयं यदि परिपालयामः, सङ्कोचं धैर्यं विहाय धाराप्रवाहिताम् आनेतुं शक्नुमः, तर्हि अवश्यं वयं संस्कृतक्षेत्रे देवो भूत्वा देवतां यजेत् इमां पङ्क्तिं सार्थकां कर्तुं शक्नुमः। पुनः वेदवाक्यं यदस्ति खलु, कृतं मे दक्षिणे हस्ते
जयो मे शब्याहिता तदा वयं अस्माकं वामहस्ते अस्माकं जीवने विजयं प्राप्तुं शक्नुमः। यल्लक्ष्यं स्वीकृत्य वयं चलन्तः स्मः तल्लक्ष्यं पुनः भारतं विश्वगुरुरूपेण प्रतिष्ठापितं भवेत्, तद्भाषागौरवेण भविष्यति। तल्लक्ष्यं वयं जयो मे शब्याहिता यदस्ति तद्वयं साधयितुं शक्नुमः, अस्माकं जीवने अस्मिन् हस्ते विजयं प्राप्तुं शक्नुमः। इत्येवम् उक्त्वा भवद्भ्यः सर्वान् प्रणम्य